गरुडाय च गौरी शिववायुवराय अंजनी सुताय च अग्निपञ्चकाजाताय आञ्जनेयाय मङ्गलम् अग्निपञ्चकाजाताय आञ्जनेयाय मङ्गलम् वैशाखे मासि कृष्णायां दशाम्यां मन्नवासरे वैशाखे मासि कृष्णायां दशाम्यां मन्नवासरे पूर्वाभाद्रा प्रभूताय आञ्जनेयाय मङ्गलम् पंचाननाय भीमाय कालने हराय च पंचाननाय भीमाय कालने हराय च कौंडिन्य गोत्र जाताय आञ्जनेयाय मङ्गलम् सुवर्चला कलत्राय चतुर्भुजाधराय च सुवर्चला कलत्राय चतुर्भुजाधराय च पुष्पारूढाय वीराय आञ्जनेयाय मङ्गलम् दिव्यमङ्गलादेहाय पीताम्बरधराय च दिव्यमङ्गलादेहाय पीताम्बरधराय च तप्तकाञ्चनापूर्णाय आञ्जनेयाय मङ्गलम् करुणारसवर्णाय फलापूपप्रयाय च करुणारसवर्णाय फलापूपप्रयाय च माणिक्यहारकण्ठाय आञ्जनेयाय मङ्गलम् भक्तरक्षणाशीलाय जानकी शोकहारिणे भक्तरक्षणशीलाय जानकी शोकहारिणे सृष्टिकारणभूताय आञ्जनेयाय मङ्गलम् ब्रह्मवनविहाराय गन्धमादनावासिने ब्रह्मावनविहाराय गन्धमादनावासिने सर्वलोकैकनाथाय आञ्जनेयाय मङ्गलम् सर्वलोकैकनाथाय आञ्जनेयाय मङ्गलम् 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 मङ्गलम्